ओम श्री गुरुभ्यो नमः। हरिः ओम। नवो नवो भवति नवो नव इति नमः। नवः भवति जायमानः जायमानोऽह्नाम् केतुः केतुरुषसाम् उषसामेति एत्यग्रे अग्र इत्यग्रे भागं देवेभ्यः देवेभ्यो विदधाति तथात्यायन् आयन् आयन्नित्यायन् प्रचन्द्रमाः चन्द्रमास्तिरति तिरति दीर्घम् दीर्घमायुः आयुरित्यायुः यमादित्याः आदित्या अगुंशुम् अगुंशुमाप्याययन्ति आप्याययन्ति यम् आप्याययन्तीत्याप्याययन्ति यमक्षितम् अक्षितमक्षितयः अक्षितयः पिबन्ति पिबन्तीति पिबन्ति खेन नः नो राजा राजा वरुणः वरुणो बृहस्पतिः बृहस्पतिरा आप्याययन्तु प्याययन्तु भुवनस्य भुवनस्य गोपाः गोपा इति गोपाः प्राच्यान् दिशि दिशि त्वमिन्द्र इन्द्रासि असि राजा राजोता उदोदीच्याम् उदीच्याम् वृत्रहन् वृत्रहन् वृत्रः वृत्रहन्निति वृत्रहन् वृत्रहासि वृत्रहेति वृत्रः असीत्यसि यत्र यन्ति यन्ति श्रोत्याः श्रोत्यास्तते तज्जितम् जिदन्ते ते दक्षिणतः दक्षिणतो वृषभः वृषभ एधि हव्यः हव्य इति हव्यः इन्द्रो जयाति जयाति न परा पराजयातै जयाता अधिराजः अधिराजो राजसो अधिराज इत्यधिराजः राजसु राजयाति राजस्विति राजसु राजयातीति राजयाति विश्वाहि हि भूयाः भूयाः पृतनाः पृतना अभिष्टेः अभिष्टेरुपसद्यः उपसद्यो नमस्यः उपसद्य इत्युपसद्यः नमस्यो यथा यथा सत् असदित्यसत् अस्येत इदेव एव प्ररिरिचे रिरिचे महित्वम् महित्वम् दिवः महित्वमिति महित्वम् दिवः पृथिव्याः पृथिव्याः पर्यन्तरिक्षात् अन्तरिक्षादित्यन्तरिक्षात् स्वराडिन्द्रः स्वराडिति स्वराट् इन्द्रोदमे दमः विश्वगोर्तः विश्वगोर्तस्वरिः
विश्वगोर्त इति विश्वगोर्तः स्वरिरमत्रः अमत्रो ववक्षे ववक्षे रणाय रणायेति रणाय अभित्वा त्वा शूर शूरनो नुमः नो नुमो दुग्धाः अदुग्धा इव इव धेनवः धेनव इति धेनवः ईशानमस्य अस्य जगतः जगतः सुभद्रशम् सुभद्रशमीशानम् सुभद्रशमिति सुभद्रशम् ईशानमिन्द्र इन्द्र तस्थुषः तस्थुष इति तस्थुषः त्वामिति इद्धि हि हवामहे हवामहे साता साता वाजस्य वाजस्य कारवः कारव इति कारवः त्वां वृत्रेषु वृत्रेष्विन्द्र इन्द्र सत्पतिं सत्पतिं नरः सत्पतिमिति सत्पतिं नरस्त्वां त्वां काष्ठासु काष्ठास्वर्वतः अर्वत इत्यर्वतः यद्यावः द्याव इन्द्र इन्द्रते ते शतं शतकं शतं शतं भूमिः भूमिरुत उत स्युः स्युरिति स्युः नत्वा त्वा वज्रिन् वज्रिन् सहस्रम् सहस्रकुं सूर्याः सूर्या अनु न जातम् जातमष्ट अष्टरोदसी रोदसी इति रोदसी पिबा सोमम् सोममिन्द्र इन्द्रमन्दतो मन्दतो त्वायम् यन्ते ते सुषाव सुषाव हर्यश्व हर्यश्वाद्रिः हर्यश्वेति हरि अश्व अद्रिरित्यद्रिः सोतर्बाहुभ्याम् बाहुभ्यागुं सुयतः बाहुभ्यामिति बाहुभ्याम् सुयतो न सुयत इति सुयतः नार्वा अर्वेत्यर्वा रेवतीर्नः नः सधमादः सधमाद इन्द्रे सधमाद इति सधमादः इन्द्रे सन्तु सन्तु तुविवाजाः तुविवाजा इति तुविवाजाः क्षुमन्तो याभिः याभिर्मदेम मदेमेति मदेम उदग्ने अग्ने शुचयः शुचयस्तव तव विज्योतिषा ज्योतिषोत् उदो उद्यम् त्यञ्जातवेदसम् जातवेदसं सप्त जातवेदसमिति जातवेदसम् सप्तत्वा त्वा हरितः हरितो रथे रथे वहन्ति वहन्ति देव देव सूर्या सूर्येति सूर्या श्रोतिष्केशं विचक्षण श्रोतिष्केशमिति श्रोतिः केशम् विचक्षणेति विचक्षण चित्रम् देवानाम् देवानामुत उदगात् अगादनीकम् अनीकम् चक्षुः चक्षुर्मित्रस्य मित्रस्य वरुणस्य
वर्णस्याग्नेः अग्नेरित्यग्नेः आप्राः अप्राद्यावा पृथिवी द्यावा पृथिवी अन्तरिक्षम् द्यावा पृथिवी इति द्यावा पृथिवी अन्तरिक्षगुं सूर्यः सूर्य आत्मा आत्मा जगतः जगतस्तस्थुषः तस्थुषश्च चेति च विश्वे देवाः देवा ऋतावृधः ऋतावृध ऋतुभिः ऋतावृध इत्यृतावृधः ऋतुभिर्हवनः श्रुतः ऋतुभिरित्यृतुभिः हवनः श्रुत इति हवनः श्रुतः जुषन्तायुज्यम् युज्यम् पयः पय इति पयः विश्वे देवाः देवाः शृणुत शृणुतेमम् इमगम् हवम् हवम् मे ये अन्तरिक्षे अन्तरिक्षे ये य उपद्यविष्ठ स्थितिस्थ ये अग्निजिह्वाः अग्निजिह्वा उत अग्निजिह्वा इत्यग्निजिह्वाः उत वा यजत्राः यजत्रा आसद्य आसद्यास्मिन् आसद्येत्यासद्य अस्मिन् बर्हिषि बर्हिषि मादयध्वम् मादयध्वमिति मादयध्वम् ॐ विश्वरूपो वै विश्वरूप इति विश्वरूपः वै त्वाष्ट्रः त्वाष्ट्रः पुरोहितः पुरोहितो देवानां पुरोहित इति पुरोहितः देवानामासीत् आसीत् स्वश्रियः स्वश्रियोऽसुराणाम् असुराणाम् तस्य त्रीणि शीर्षाणि शीर्षाण्यासन् आसन् सोमपानम् सोमपानकम् सुरापानम् सोमपानमिति सोमपानम् सुरापानमन्नादनम् सुरापानमिति सुरापानम् अन्नादनगुंसः अन्नादनमित्यन्नादनम् स प्रत्यक्षम् प्रत्यक्षम् देवेभ्यः प्रत्यक्षमिति प्रत्यक्षम् देवेभ्यो भागम् भागमवदते अवदत् परोक्षम् परोक्षमसुरेभ्यः परोक्षमिति परः अक्षम् असुरेभ्यः सर्वस्मै सर्वस्मै वै प्रत्यक्षम् प्रत्यक्षम् भागम् प्रत्यक्षमिति प्रत्यक्षम् भागम् वदन्ति वदन्ति यस्मै यस्मा एव परोक्षम् परोक्षम् वदन्ति परोक्षमिति परः अक्षम् वदन्ति तस्य भागः भाग उदितः उदितस्तस्मात् तस्मादिन्द्रः इन्द्रो बिभेद अबिभेदीदृङ् वै राष्ट्रम् विपर्यावर्तयति पर्यावर्तयतीति आवर्तयति इति तस्य वज्रम् वज्रमादाय
आदाय शीर्षाणि आदायेत्यादाय शीर्षाण्यच्छिनते अच्छिनद्यते यत्सोमपानम् सोमपानमासीत् सोमपानमिति सोमपानम् आसीत् सः स कपिञ्जलः कपिञ्जलोऽभवत् अभवद्यत् यत्सुरापानम् सुरापानपुंसः सुरापानमिति सुरापानम् सकलविङ्गः कलविङ्गो यत् यदन्नादनम् अन्नादनपुंसः अन्नादनमित्यन्न अदनम् स तित्तिरिः तित्तिरिस्तस्य तस्याञ्जलिना अंजलिना ब्रह्महत्यामिति ब्रह्महत्याम् उपगृह्णात् अगृह्णात्ताम् तागुं संवत्सरमभिभः संवत्सरमिति संवत्सरम् अभिभस्तम् तम् भूतानि भूतान्यभि अभ्यक्रोशन् अक्रोशन् ब्रह्महन्निति ब्रह्महन् इति सः स उपासीदत् असीददस्यै अस्यै ब्रह्महत्यायै तृतीयम् ब्रह्महत्याया इति ब्रह्महत्यायै तृतीयम् गृहाणेति इति सा ब्रवीत् अब्रवीद्वरम् वृणै खातात् परा भविष्यन्ति मन्ये परा भविष्यन्तीति परा भविष्यन्ति मन्ये ततो मा परा भूवमिति इति पुरा ते संवत्सरादपि संवत्सरादिति संवत्सरात् अपि रोहादिति इत्यब्रवीत् अब्रवीत् तस्मात् पुरा संवत्सरात् पृथिव्यै संवत्सरादिति संवत्सरात् पृथिव्यै खातमपि रोहति वारे वृतगुंहि वारे वृतमिति वारे वृतम् ह्यस्यै तृतीयम् ब्रह्महत्यायै ब्रह्महत्याया इति ब्रह्महत्यायै प्रत्यगृह्णात् अगृह्णात् तत्स्वकृतम् स्वकृतमिति स्वकृतम् इरिणमभवत् तस्मादाहिताग्निः श्रद्धा देवः आहिताग्निरित्याहिता अग्निः श्रद्धा देव स्वकृते श्रद्धा देव इति श्रद्धा देवः स्वकृत इरिणे स्वकृत इति स्वकृते इरिणेन नाम अवस्येत् ब्रह्महत्यायै
ब्रह्महत्यायै ब्रह्महत्याया इति ब्रह्महत्यायै शेषः शेषवर्णः वर्णः सः स वनस्पतीन् वनस्पतीनुप उपासीदते असीददस्यै अस्यै ब्रह्महत्यायै ब्रह्महत्यायै तृतीयम् ब्रह्महत्याया इति ब्रह्महत्यायै तृतीयम् प्रतिगृह्णीत गृह्णीतेति इति ते ब्रुवन् अब्रुवन् वरम् वृणामहे वृक्णात् परा भविष्यन्तो मन्यामहे परा भविष्यन्त इति परा भविष्यन्तः मन्यामहे ततः ततो मा परा भूमेति आव्रश्चनाद्वः आव्रश्चनादित्याव्रश्चनात् वो भूयागंस उत्तिष्ठान् तिष्ठानिति इत्यब्रवीत् अब्रवीत् तस्मादाव्रश्चनात् वृक्षाणाम् आव्रश्चनादित्याव्रश्चनात् वृक्षाणाम् भूयागंस उत्तिष्ठन्ति वारे वृतगुंहि वारे वृतमिति वारे वृतम् येषाम् तृतीयम् ब्रह्महत्यायै ब्रह्महत्याया इति ब्रह्महत्यायै प्रत्यगृह्णन् अगृह्णन् सः स निर्यासो भवत् निर्यास इति निःयासः अभवत् निर्यासस्य न निर्यासस्येति निःयासस्य आस्यम् ब्रह्महत्याया इति ब्रह्महत्यायै शेषः एष वर्णः अथो खलु अथो इत्यथो खलु यः य एव लोहितो यः यो आव्रश्चनात् निर्येषति आव्रश्चनादित्याव्रश्चनात् निर्येषति तस्य निर्येषतीति निःयेषति तस्य नास्यम् काममन्यस्य सह स्त्रीशगुं सादमिति स्त्रीशगुं सादम् उपासीदते अस्यै ब्रह्महत्यायै तृतीयम् ब्रह्महत्याया इति ब्रह्महत्यायै तृतीयम् प्रतिगृह्णीत गृह्णीतेति इति ताः अब्रुवन् वरम् वृणामः ऋत्वियात् प्रजाम् विन्दामहे प्रजामिति प्रजाम्
विन्दामहै कामम् काममा आविजनितोः विजनितोऽस्सं विजनितोरिति विजनितोः सम्भवाम भवामेति इति तस्मात् तस्मादृत्यात् स्त्रियः स्त्रियः प्रजाम् विन्दन्ते प्रजामिति प्रजाम् विन्दन्ते कामम् काममा आविजनितोः विजनितोऽस्सं विजनितोरिति विजनितोः सम्भवन्ति भवन्ति वारे वृतगुंहि वारे वृतमिति वारे वृतम् ह्यासाम् आसाम् तृतीयम् ब्रह्महत्यायै प्रति ब्रह्महत्याया इति ब्रह्महत्यायै प्रत्यगृह्णन् अगृह्णन् सा मलवद्वासा अभवत् मलवद्वासा इति मलवत् वासाः अभवत् तस्मात् मलवद्वाससा न मलवद्वाससेति मलवत् वाससा न संवदेत वदेत न सह आसीत नास्याः अस्या अन्नमद्यात् ब्रह्महत्याया इति ब्रह्महत्यायै एषा वर्णम् प्रतिमुच्यास्ते प्रतिमुच्येति प्रतिमुच्य आस्तेथो अथो खलु अथो इत्यथो आहुरभ्यञ्जनम् वाव अभ्यञ्जनमित्यभिअञ्जनम् वाव स्त्रिया अन्नमभ्यञ्जनम् अभ्यञ्जनमेव अभ्यञ्जनमित्यभिअञ्जनम् एव न प्रतिगृह्यम् कामम् प्रतिगृह्यमिति प्रतिगृह्यम् काममन्यदिति इति याम् मलवद्वाससम् सम्भवन्ति मलवद्वाससमिति मलवत् वाससम् सम्भवन्ति यः सम्भवन्तीति सम्भवन्ति यस्ततः ततो जायते सः सोऽभिषस्तः अभिषस्त इत्यभिषस्तः यामरण्ये तस्यै स्तेनो याम् पराचीम् तस्यै ह्रीतमुख्यपगल्भः ह्रीतमुखीति ह्रीतमुखी अपगल्भ इत्यपगल्भः या स्नाति तस्या अप्सु मारुकः अप्सित्यपसु मारुको अभ्यङ्के तस्यै अभ्यङ्क इत्यभिअङ्के तस्यै दुश्चर्मेति दुश्चर्मा या प्रलिखते तस्यै
प्रलिखत इति प्रलिखते तस्यै खलतिः खलतिरपमारी अपमारीया अपमारीत्यपमारी यान्ते आन्ते तस्यै आन्त इत्या अन्ते तस्यै काणः काणो या या दतः दतो धावते धावते तस्यै तस्यै श्यावदन् श्यावदनुया श्यावदन्निति श्यावदन् या नखानि नखानि निगृह्णते निगृह्णते तस्यै निगृह्णत इति निगृह्णते तस्यै कुणखी कुणखी या कृणत्ति कृणत्ति तस्यै तस्यै क्लीबः क्लीबो या या रज्जुं रज्जुगुं सृजति सृजति तस्याः तस्या उद्बन्धुकः उद्बन्धुको या उद्बन्धुक इत्युद्बन्धुकः या पर्णेन पर्णेन पिबति पिबति तस्याः तस्या उन्मादुकः उन्मादुको या उन्मादुक इत्युन्मादुकः या खर्वेण खर्वेण पिबति पिबति तस्यै तस्यै खर्वः खर्वस्तिस्रः तिस्रो रात्रिः रात्रिर्व्रतम् व्रतम् चरेत् चरेदञ्जलिना अञ्जलिना वा पिबेत् पिबेद खर्वेण अखर्वेण वा पात्रेण पात्रेण प्रजायै प्रजायै गोपीठाय प्रजाया इति प्रजायै गोपीठायेति गोपीठाय पश्चा हतपुत्रः हतपुत्रो वीन्द्रम् हतपुत्र इति हतपुत्रः वीन्द्रगुं सोमम् वीन्द्रमिति वीन्द्रम् सोममा आहरत् आहरत्तस्मिन् तस्मिन्निन्द्रः इन्द्र उपहवम् उपहवमैच्छत उपहवमित्युपहवम् ऐच्छतम् तन्न नोप उपाह्वयत आह्वयत पुत्रम् पुत्रम् मे वधीः अवधीरिति इति सः स यज्ञवेषसम् यज्ञवेषसम् कृत्वा यज्ञवेषसमिति यज्ञवेषसम् कृत्वा प्रासः प्रासः सोमम् प्रासहेति प्रासः सोममपिबत् अपिबत्तस्य तस्य यत् यदत्यशिष्यत अत्यशिष्यत तत् अत्यशिष्यतेत्यति अशिष्यत तत्त्वष्टा त्वष्टाहवनीयम् आहवनीयमुप आहवनीयमित्याहवनीयम् प्रावर्तयत् अवर्तयत् स्वाहा स्वाहेन्द्रशत्रुः इन्द्रशत्रुर्वर्धस्व इन्द्रशत्रुरिजेन्द्रशत्रुः वर्धस्वेति इति यत् यदवर्तयत् अवर्तयत् तत् तद्वृत्रस्य वृत्रस्य वृत्रत्वम् वृत्रत्वं यत् वृत्रत्वमिति वृत्रत्वम् यदब्रवीत् अब्रवीत् स्वाहा
स्वाहेन्द्रशत्रुः इन्द्रशत्रुर्वर्धस्व इन्द्रशत्रुरितीन्द्रशत्रुः वर्धस्वेति इति तस्मात् तस्मादस्य अस्येन्द्रः इन्द्रशत्रुः शत्रुरभवत् अभवत् सः स सम्भवन्नग्निशोमो सम्भवन्निति सम्भवन् अग्निशोमावभि अग्निशोमावित्यग्नि सोमो समभवत् अभवत् सः स इषुमात्रम् विश्वम् इषुमात्रम् विश्वङ्गवर्धत अवर्धत सः स इमान् लोकान् अवृणोद्यत् यदिमान् लोकान् अवृणोत् तद्वृत्रस्य वृत्रत्वम् तस्मात् वृत्रत्वमिति वृत्रत्वम् तस्मादिन्द्रः इन्द्रो बिभेत् अबिभेत्सः स प्रजापतिमिति प्रजापतिम् उपाधावत् अधावच्छत्रुः शत्रुर्मे जनि अजनीति इति तस्मै वज्रकम् सिक्त्वा प्रायच्छत् अयच्छदेतेन जहीति इति तेनाभि आयततौ अग्निशोमावित्यग्नि सोमौ आवमन्तः अन्तस्वः स्व इति मम वै युवग्रस्थः स्थ इति इत्यब्रवीत् मामभि इतमिति इति तौ भागधेयमैच्छेताम् भागधेयमिति भागधेयम् ऐच्छेताम् ताभ्यामेतम् अग्निशोमीयमेकादशकपालम् अग्निशोमीयमित्यग्नि सोमीयम् एकादशकपालम् पूर्णमासे एकादशकपालमित्येकादशकपालम् पूर्णमासे पूर्णमास इति पूर्णमासे प्रायच्छत् अयच्छत्तौ अभिसन्दष्टौ वै सन्दष्टाविति सन्दष्टौ वै स्वः स्वो न शक्नुवः ऐतुमित्याएतुम् इति सः स इन्द्रः इन्द्र आत्मनः शीतरूरावजनयत् शीतरूराविति शीतरूरौ अजनयत्तत्
तच्छीतरूरयोः शीतरूरयोर्जन्म शीतरूरयोरिति शीतरूरयोः जन्म यः य एवं शीतरूरयोः शीतरूरयोर्जन्म शीतरूरयोरिति शीतरूरयोः जन्म वेदना श्रियक्तान्ताय कल्याण निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय